नटराजस्तोत्रम् नादे च वारामसुन्दरवण्डी ताङ्गरीं जदेन्दुगङ्गालासा तत्तु मङ्गम नादोऽप्यवधिष्ठुता वैभवङ्घ्रीं चिदम्बरेशं ह्यति भावयामि आनन्दनृदा समये नाथनायकस्य बदरविन्दमणिपुरा सिञ्चितानि आनन्दयन्ति मदयन्ति विमोहयन्ति रोमाञ्चयन्ति नयनानि क्रूधरतयन्ति अधवत्र पतज्जलेः करुणाय द्वंव्याघ्रबधस्य स प्रीत्यार्तं नटराजकुञ्चिता पदं साक्षतायो तण्डवं कृत्वदवागरोः स्वकीया पदको हर्षप्तिमत्तौ दाता सकशतरसनमेव हेतुरभवन न दृचयादादनमुते कृपासमुद्रसुमगं त्रिनेत्रं जटाधरं पार्वती वामभागं सत्यशिवं रुद्रमानन्दमूर्तिं सीताम्बरेशं ह्यति पावयामि ध्यायेत्कोटिरविप्रभं तृणायनं सीटमसु गङ्गाधरं दक्षिणकृस्थितवामुकुञ्जितपं सार्तुला समोत्थृतं बहिन्नमदोतला मादपायं तमारुगं वामेष्टितं सयामलं कलहराब्जप्रसूपीक्षुमाकादिकरं देवीं सेबीशं सदा द्वितीयः।